प्रभुं प्राणनाथं विभुं विश्वनाथं जगन्नातनाथं सदानन्दबाजम् भवद्भव्यभूतेश्वरं भूतनाथं शिवं शङ्करं शम्भुमीशानमीडे गलेरुण्डमालं तनौ सर्पजालं महाकालकालं गणेशादिपालम् जटाजूत शिवं शङ्करं शम्भुमेशानमीळे मुदा माकरं मण्डनं मण्डयन्तं महामण्डलं भस्मभूषादरन्तम् अनादिं ह्यपारं महामोहमारम् शिवं शङ्करं शम्भुमीशानमीडे वठादो निवासं महाटाट्टहासं महापापनाशं सदा गिरीशं गणेशं सुरेशं महेशं शिवं शङ्करं शम्भुमीशानमीडे गिरीन्द्रात्मजा सङ्गृहीतार्थदेहं गिरौ संस्थितं सर्वदापन्नगेऽहं परब्रह्मब्रह्मादिभिर्वन्द्यमानं शिवं शङ्करं शम्भुमेशानमीडे कपालं त्रिशूलं खराभ्यां ददानं, पदां, पदाम्बोजनं रायकामं ददानां बलिवर्धमानां सुराणां प्रधानं शिवं शङ्करं शम्भुमेशानमीळे शें शरच्चन्द्रखात्रं धनानन्दपात्रं त्रिनेत्रं पवित्रं धनेशस्य मित्रम् अपर्णाकलत्रं कलत्रं सदा सच्चरित्रं शिवं शङ्करं हरं सर्पहारं चिथाबुविहारं भवं वेदसारं सदा निर्विकारम् श्मशाने वसन्तं मनोजं दहन्तं शिवं शङ्करं शम्भुमीशानमीले स्वयं यः प्रभाते नरशूलपाने पठेत्स्तोत्ररत्नम् विह प्राप्य रत्नं सुपुत्रं सुधान्यं सुमित्रं कलत्रं विचित्र्यै मोक्षं प्रयाति विचित्र्यै मोक्षं प्रयाति